श्रीमद्भगवद्गीता सुपनिषत्सु ब्रह्म विद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे दशमोऽध्यायः विभूतियोगो नाम। श्रीभगवानुवाच प्रभवं न महर्षय अहम् आदिर्हि देवानां महर्षिणां च सर्वशः यो मां यमनादिं हिंसा समता तुष्टि तपोदानं यशो यशः भवन्ति भावो भूतानां मतेव पृथक् विधा। महर्षय सर्वपूर्वे चत्वारो मनवस्तथा मद्भावा मानसा जाता मद्भावा मानसा जाता ईशाम लोक इमाः प्रजा। एतां विभूतिनां यो मां वेत्ति तत्वतः सोविकम्पेन योगेन युज्यते नात्र संशय। अहं सर्वस्य प्रभवो मत्ते सर्वं प्रवर्तते इति मत्वा भजन्ते माम् उदा भावसमन्विता। मच्चित्त मद्गत प्राणा बोधयन्तः परस्परम् कथयन्तश्च मां नित्यं तुष्यन्ति च रमन्ति च। तेषां सततयुक्तानां भजन्तां प्रीतिपूर्वकं ददामि बुद्धियोगं तं येन मामुपयन्ति ते। तेषामेवानुकं पार्थ अहम् अज्ञानं जं तमः नाश्याम् आत्मा भावस्तु ज्ञानदीपेन भास्वता। Now Arjun speaks. So Sri Arjun Vacha Param Brahma Param Dhamam परम ब्रह्मा परम धाम पवित्रम परम भवान पुरुषम शाश्वतम दिव्यम आदिदेवा मजम विभु। आहुस्त्वां ऋषयः सर्वे देवर्षि नारदस्तथा असितो देवलो व्यासः
स्वयं चैव ब्रवीषि मे। सर्वमेतद्धूतं मन्याः यन्मां वदसि केशव, न हि ते भगवन् व्यक्तिं विदुर्देवा न दानव। स्वयमेवात्मनात्मानं वेत्ति त्वं पुरुषोत्तमं, स्वयमेवात्मनात्मानं वेत्ति त्वं पुरुषोत्तमं भूतभावन भूतेश देवदेव जगत्पते। वक्तुमहर्षय शेषेण दिव्या यात्मविभूतयः याभि विभूतिभिर्लोका निमां त्वं व्यापय तिष्ठसि। कथं विद्यामहं योगी स्वां सदा परिचिन्तयन् केषु केषु च भावेषु चिन्त्योऽस्मि भगवन्मया। विस्तरेणात्मानो योगम् विभूतिं च जनार्दन भूयः कथयः तृप्तिर्हि शृण्वतो नास्ति मे अमृतः। Now Arjun stops and Sri Krishna replies, Shri Bhagwan uvacha hantate katasyami दिव्या यात्म विभूतयः राध्यान्तः कुरुश्रेष्ठ नास्त्यन्तो विस्तरस्य मयि। The last shloka before 20th shloka, then I am reading by heart. So this is the last shloka.
अहमात्मा गुणकेश सर्वभूता क्षयस्थितः अहम आदिश्च मध्यम च भूतानामंत एवं च। आदित्यानामहं विष्णु ज्योतिषां रविरंशुमान् मरीचि मारुतामस्मि नक्षत्राणामहं शशि वेदानां सामवेदोऽस्मि देवानामस्मि वासवः इंद्रियाणां मनश्चास्मि भूतानामस्मि चेतनः। रुद्राणां शंकरश्चास्मि वित्तेषु यक्षरक्षसां वसूनां पावकश्चास्मि मेरु शिखरीनामहं। पूर्वोदशां च मुख्यं माम विद्धि पार्थ बृहस्पतिं सेनानीनामहं स्कन्दः सरसामस्मि सागरः। महर्षीणां भृगुरहं गिरामस्य मेकामक्षरं यज्ञानां जपयज्ञोऽस्मि स्थावराणां हिमालयः। अश्वतः सर्ववृक्षाणां देवर्षीणां च नारदः गंधर्वाणां चित्ररथः सिद्धानां कपिलो मुनिः। उच्चैः प्रवसमश्वानां विद्धि माम् अमृतो भवम् ऐरावतं गजेन्द्राणां नराणां च नराधिपम्। आयुधानामहं वज्रं धेनूनामस्मि कामधुक् रजनस्यास्मि कन्दर्पः सर्पानामस्मि वासुः। अनन्तश्चास्मि नागानां वरुणो यादसामहं पितॄणां अर्यमा चास्मि यमः संयमस्तामहम्। प्रह्लाद चास्मि दैत्यानां कालकलयतामहं मृगाणां च मृगेन्द्रोऽहं वैनते यक्ष च पक्षिणः। पवनपवतामस्मि रामशस्त्रदूतामहं यशानां मकरश्चास्मि षोडशामस्मि जानः। अक्षरां सर्गानाम् आदि अनंत स्वच्छ मध्यम चैवाहम् अर्जुन। आध्यात्म विद्या विद्यानां द्वाद प्रवदतामहम्। अक्षरां करोस्मि अकारः द्वन्द्व सामासिकस्य च अहमेव अक्षाय कालोदातहं विश्वतोमुखः। मृत्योः सर्वहर चाहम् उद्भवश्च भविष्यतां कीर्ति श्रीवाक्ष नारीणां स्मृति मेधा श्रुतिशम्। बृहत्सां तथा साम्नां गायत्री छन्दसामहं मासानां मार्गशीर्षोऽहं ऋतूनां कुसुमाकरः। द्यूतं छलयतामस्मि तेजस्तेजस्विनामहं जयोऽस्मि व्यवसायोऽस्मि सत्वं सत्त्ववतामहम्। वृष्णीनां वासुदेवोऽस्मि पाण्डवानां धनञ्जय मुनीनामप्यहं व्यासः कवीनाम् उष्णा कविः। दण्डो दमयन्तामस्मि नीतिरस्मि जिगीषतां मौनं चैवास्मि गुह्यानां ज्ञानं ज्ञानवतामहम्। यच्छापि सर्वभूतानां बीजं तदहम् अर्जुन न तदस्ति विना यत्स्यात् मया भूतं चराचरम्। नान्तोऽस्ति मम दिव्यानां विभूतीनां परन्तप ऐष तु देशतः प्रोक्तो विभूतिविस्तरो मया। यदा यदा विभूतिमत्सत्त्वं श्रीमधुचितर्मवेव वा तथा तदा एवावगच्छत्वं मम तेजोशतं। अथवा बहुनैतेन किं ज्ञातेन तव अर्जुन द्रष्टव्याहमिदं कृष्णम् एकांशेन स्थितो। अथ दशमोऽध्यायः सम्पूर्णः। ओम तत्सदिति श्रीमद्भगवद्गीता उपनिषत्सु ब्रह्म विद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे विभूति योगो नाम दशमोऽध्याय सम्पन्न। So today, without referring to the Gita, I have done my first memorization, and slowly I'll become fluent, so it goes into my unconscious mind. So I think the fortunate day of Janmashtami, I think I should be able to recite it fluently, but we'll give it some time because I'm not in a hurry. I have to do the chapter 6 now, Shloka 21 to 42, which I'll be going next. So we'll be slowly
going to next shloka immediately. And thank you friends, keep watching. Now what are the benefits? Why am I cycling while I am chanting? Why am I having green tea while I am chanting? Well, the more time you spend indoors, as all of us are doing, because of three reasons. One is because of the internet, one is because of the mobile, and third is because of all our financial transactions are now linked to the mobile. So most of the time we are on the mobile, we are less outdoors, we get less amount of sunlight. So that is why I go for a morning, I do the chanting in the sunlight, but because of the monsoon, the sun is not out, so I go in the evening to watch the sunset at the riverfront, where I get my daily 1 hour of sunlight. Either you have to get it at dawn, noon or dusk. Sunlight is very important, and that's why I moved this outside, so that I am getting the second hand sunlight. The sun is falling on the walls there and reflecting. And the greenery, the peepal tree and the gulmo tree give oxygen, so this is the oxygen rich atmosphere. Thirdly, my calf muscles pump blood up to the heart, keeping the heart capillaries open. The chanting increases the nitrous oxide in the blood, dilating the blood vessels and preventing heart attacks and giving more energy. And yes, 1 hour walk is there. I go for a 1 hour walk to the riverfront. It takes 30 minutes from here to the riverfront and 30 minutes back. So I go in the morning and the evening both. Sometimes I go in the morning. If I do the cycling for 1 hour, then I don't go in the evening. Sometimes I have to see the sunrise, the sunset. I definitely go. Sometimes I go to the terrace. Sometimes I go to the riverfront. Sometimes I do the cycling here. But overall, I keep myself active because movement is meditation. Secondly, yes, I do meditate, Zen helping meditation, listening to soothing music, climbing a mountain. So that exercises the calf muscles to send blood through the soleus muscles to the left ventricle and the right auricle. And so always remember to exercise, including no milk products. And I have no vitamin B12 deficiency, I am perfectly healthy. The Gita moves the tongue over the palate and Sanskrit language itself and mantra chanting. I also do the Gayatri mantra 108 times, Mahamrutyunjaya 108 times, and Mahakaleshwar Mahamrutyunjaya mantra 108 times. This is my chanting, but I have not memorized it because the most important Upanishad is the Gita Upanishad, which is the Bhagavad Gita. So I prefer to stick to something. And see, now I've perfectly done the complete chapter 10, which is the Yoga of Divine Glory, where Lord Guruvairappan, we call Lord Krishna Guruvairappan because that's our deity. So Guruvairappan is explaining to Arjuna what are the advantages of. So that's the way, and thank you very much. And now I have to go for some meetings too.